ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ, ಶುಭೋದಯ ಸ್ನೇಹಿತರೆ, ತಮ್ಮೆಲ್ರಿಗೂ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ. ಸ್ನೇಹಿತರೆ, ಇಂದು ಶುಭ ಶುಕ್ರವಾರ. ಈ ದಿನ ನಾವು ಸ್ಮರಣೆ ಮಾಡ್ತಾ ಇರುವಂಥ ದೇವಿ ಕಂಚಿ ಕಾಮಾಕ್ಷಿ ಅಂಥೇಳಿ. ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಗೊತ್ತಿರೋ ಹಾಗೆ ಕಾಮಾಕ್ಷಿ ದೇವಿ ಅಂತ ಹೇಳಿದ್ರೆ ಶಿವಶಕ್ತಿಯ ಒಂದು ರೂಪ ಅಂತ ಹೇಳ್ತೀವಿ. ಯಾಕಂದರೆ ಈ ಶಕ್ತಿ ಸ್ವರೂಪಿಣಿ ನೆಲೆಸಿರುವಂಥ ಸ್ಥಳ ಒಂದು ಅದ್ಭುತವಾದಂಥ ಶಕ್ತಿಪೀಠ. ಇದು ಇತರೆ ಶಕ್ತಿ ದೇವಿಗೆ ಮಾತ್ರ ಮೀಸಲಾಗಿರುವಂಥದ್ದು ಅಥವಾ ಸೀಮಿತವಾಗಿರುವಂಥ ಪೀಠದಂತೆ ಅಲ್ಲ. ಬದಲಾಗಿ ಶಿವನೂ ಸಹ ಶಕ್ತಿಯಲ್ಲಿ ಸಂಯೋಜನೆಗೊಂಡು ಶಿವಶಕ್ತಿಯ ಪ್ರಭಾವ ಇರುವಂಥ ಒಂದು ಶಕ್ತಿಪೀಠ ಅಂತ ಹೇಳುವಂಥದ್ದು. ಹಾಗಾಗಿ ಕಾಮಾಕ್ಷಿ ಅಂತ ಹೇಳಿದ್ರೆ ಕಾ ಮಾ ಅಕ್ಷಿ ಅಂತ ಹೇಳಿದ್ರೆ, ಇಲ್ಲಿ ಕಾ ಅಂತಂದರೆ ಸರಸ್ವತಿ ದೇವಿ, ಮಾ ಅಂತಂದರೆ ಲಕ್ಷ್ಮಿ, ಅಕ್ಷಿ ಅಂದರೆ ಕಣ್ಣುಗಳನ್ನು ಪ್ರತಿನಿಧಿಸುವಂಥದ್ದು ಅಂಥೇಳಿ. ಕಾಮಾಕ್ಷಿ ದೇವಿ ಸರಸ್ವತಿ ಲಕ್ಷ್ಮಿ ಆಕೆಯ ಎರಡು ಕಣ್ಣುಗಳಾಗಿ ನೆಲೆಸಿರುವಂಥ ದೇವಿ ಅಂತ ಹೇಳಿ ಕರೆಯುವಂಥದ್ದು. ವಿಶೇಷವಾಗಿ ಒಟ್ಟಾರೆಯಾಗಿ ಹೇಳಬೇಕು ಅಂದರೆ ಪ್ರೀತಿಯಿಂದ ಕೂಡಿದಂಥ ಕಣ್ಣುಗಳುಳ್ಳ ಭಕ್ತರನ್ನು ಹರಸುವ, ಸರಸ್ವತಿಯ ಪ್ರಭಾವದಿಂದ ವಿದ್ಯೆ ಬುದ್ಧಿ ಕರುಣಿಸುವಂಥ, ಲಕ್ಷ್ಮಿಯ ಪ್ರಭಾವದಿಂದ ಅಷ್ಟೈಶ್ವರ್ಯ ಹಾಗೂ ಸಂಪತ್ತುಗಳನ್ನು ನೀಡುವಂಥ, ಶಿವನ ಪ್ರಭಾವದಿಂದ ಕಷ್ಟಗಳನ್ನು ಹೋಗಲಾಡಿಸುವಂಥ ದೇವಿಯನ್ನು ನಾವು ಕಾಮಾಕ್ಷಿ ಅಂತ ಹೇಳಿ ಆರಾಧನೆಯನ್ನು ಮಾಡ್ತೀವಿ. ಈಕೆ ಒಂದು ಮಂತ್ರವನ್ನು ತಾವು ಪಾರಾಯಣ ಮಾಡಬೇಕು ಅಂಥೇಳಿ ನನಗೆ ಒಬ್ಬರು ಕಮೆಂಟನ್ನು ಹಾಕಿದರು. ಹಾಗಾಗಿ ಈ ಶುಕ್ರವಾರ ನಾನು ಶುಭ ಶುಕ್ರವಾರ ಆಗಿರುವಂಥ ಕಾರಣ ಕಂಚಿ ಕಾಮಾಕ್ಷಿ ಅಮ್ಮನವರ ಒಂದು ವಿಶೇಷ ಶಕ್ತಿ ಮಂತ್ರವನ್ನು ನಾನು ನಿಮಗೆ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಶ್ಲೋಕವನ್ನು ಕೊಟ್ಟಿರ್ತೀನಿ, ತಾವು ಕೂಡ ಚೆಕ್ ಮಾಡಿ ನನ್ನ ಜೊತೆ ಪಾರಾಯಣವನ್ನು ಮಾಡಬಹುದು. ಈ ಶ್ಲೋಕವನ್ನು 108 ಬಾರಿ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ಪೂರ್ಣವಾಗಿ ಶ್ಲೋಕ ಕೇಳಿ. ಈಗಾಗಲೇ ನಾನು ಈ ಒಂದು ಶ್ಲೋಕದ ವಿಶೇಷತೆ ಅಥವಾ ಈ ತಾಯಿಯ ವಿಶೇಷತೆಯನ್ನು ಹೇಳಿದ್ನಲ್ಲ, ವಿದ್ಯೆ ಬುದ್ಧಿಯನ್ನು ಕರುಣಿಸೋದ್ರ ಜೊತೆಗೆ ಅಷ್ಟೈಶ್ವರ್ಯ ಸಂಪತ್ತುಗಳನ್ನು ನೀಡುವಂಥವಳು, ಜೊತೆಗೆ ಶಿವನ ಪ್ರಭಾವದಿಂದ ನಿಮ್ಮ ಕಷ್ಟಗಳನ್ನು ಕೂಡ ಹೋಗಲಾಡಿಸುವಂಥ ದೇವಿ ಕಾಮಾಕ್ಷಿ ಅಂಥೇಳಿ ಆಕೆಯ ವಿಶೇಷ ಸ್ತೋತ್ರ ಪಾರಾಯಣವನ್ನು ಈ ದಿನ ಮಾಡೋಣ. ತಾಯಿಯನ್ನು ನಮಸ್ಕಾರ ಮಾಡಿಕೊಂಡು ಮನಸ್ಸಿನಲ್ಲಿ ಆಕೆಗೆ ನಿಮ್ಮ ಕಷ್ಟ ಕಾರ್ಪಣೆಗಳು, ನೋವು, ದುಃಖ, ದುಮ್ಮಾನಗಳೇನೇನಿದೆ ಅದನ್ನೆಲ್ಲ ಹೇಳಿಕೊಂಡು ಶ್ಲೋಕವನ್ನು ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ಅಮ್ಮನವರ ಪೂರ್ಣ ಅನುಗ್ರಹ ನಿಮಗೆ ಸಿಗಲಿ ಅಂಥೇಳಿ ಪ್ರಾರ್ಥಿಸ್ತಾ ಶ್ಲೋಕ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಕಾಂಚೀನೂಪುರರತ್ನಕಂಕಣಲಸತ್ಕೇಯೂರಹಾರೋಜ್ವಲ ಕಾಶ್ಮೀರಾರುಣಕಂಚುಕಾಂಚಿತಕುಚಾಂ ಕಸ್ತೂರಿಕಾಚರ್ಚಿತಾಂ ಕಲ್ಹಾರಾಂಚಿತಹಸ್ತಯುಗ್ಮಲಸಿತಾಂ ಕಾರುಣ್ಯಕಲ್ಲೋಲಿನೀಂ ಕಾಮಾಕ್ಷೀಂ ಕಲಯಾಮಿ ಕಲ್ಪಲತಿಕಾಂ ಕಾಂಚೀಪುರೀ ದೇವತಾಂ. ಕಾಂಚೀನೂಪುರರತ್ನಕಂಕಣಲಸತ್ಕೇಯೂರಹಾರೋಜ್ವಲ ಕಾಶ್ಮೀರಾರುಣಕಂಚುಕಾಂಚಿತಕುಚಾಂ ಕಸ್ತೂರಿಕಾಚರ್ಚಿತಾಂ ಕಲ್ಹಾರಾಂಚಿತಹಸ್ತಯುಗ್ಮಲಸಿತಾಂ ಕಾರುಣ್ಯಕಲ್ಲೋಲಿನೀಂ ಕಾಮಾಕ್ಷೀಂ ಕಲಯಾಮಿ ಕಲ್ಪಲತಿಕಾಂ ಕಾಂಚೀಪುರೀ ದೇವತಾಂ. ಕಾಂಚೀನೂಪುರರತ್ನಕಂಕಣಲಸತ್ಕೇಯೂರಹಾರೋಜ್ವಲ ಕಾಶ್ಮೀರಾರುಣಕಂಚುಕಾಂಚಿತಕುಚಾಂ ಕಸ್ತೂರಿಕಾಚರ್ಚಿತಾಂ ಕಲ್ಹಾರಾಂಚಿತಹಸ್ತಯುಗ್ಮಲಸಿತಾಂ ಕಾರುಣ್ಯಕಲ್ಲೋಲಿನೀಂ ಕಾಮಾಕ್ಷೀಂ ಕಲಯಾಮಿ ಕಲ್ಪಲತಿಕಾಂ ಕಾಂಚೀಪುರೀ ದೇವತಾಂ. ಕಾಂಚೀನೂಪುರರತ್ನಕಂಕಣಲಸತ್ಕೇಯೂರಹಾರೋಜ್ವಲ ಕಾಶ್ಮೀರಾರುಣಕಂಚುಕಾಂಚಿತಕುಚಾಂ ಕಸ್ತೂರಿಕಾಚರ್ಚಿತಾಂ ಕಲ್ಹಾರಾಂಚಿತಹಸ್ತಯುಗ್ಮಲಸಿತಾಂ ಕಾರುಣ್ಯಕಲ್ಲೋಲಿನೀಂ ಕಾಮಾಕ್ಷೀಂ ಕಲಯಾಮಿ ಕಲ್ಪಲತಿಕಾಂ ಕಾಂಚೀಪುರೀ ದೇವತಾಂ. काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवतां। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवतां। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवतां। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवतां। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवतां। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवतां। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवतां। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवतां। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वला काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वला काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वला काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वला काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वला काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वला काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वला काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वला काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्। काञ्चीनूपुररत्नकङ्कणलसत्केयूरहारोज्ज्वल। काश्मीरारुणकञ्चुकाञ्चितकुचां कस्तूरिकाचर्चितां कल्हाराञ्चितहस्तयुग्मलसितां कारुण्यकल्लोलिनीं कामाक्षीं कलयामि कल्पलतिकां काञ्चीपुरी देवताम्।